सदंगते क्षीरेण स्नापयामि सत्योजातं प्रपद्यामि सत्योजाताय वै नमो नमः भवे भवे नादि भवे भवस्तमां भवोद्भवाय नमः श्रीवीरभद्रेश्वर स्वामिने नमः क्षीरस्नानं समर्पयामि क्षीरस्नानानन्तरं तदिस्नानं ओम श्रीग्रावर्ण अकारशं निष्णारस्य सवाजिनः सुरभिनामकाकरत्प्रणः योगं शितारिषत् रत्नास्नापयामि वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः करविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमदनाय नमः सर्वभूतगमनाय नमः मनोन्मनाय नमः शुक्रमसिद्धोदरसुतेजोसुदेवो तच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येन स्नापयामि अघोरेभ्यो घोरघोरभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः आज्यस्नानं समर्पयामि आज्यस्नानानन्तरं मधुस्नानं मधुवातेति मधुवातारुताय देवरक्षरन्ति सिन्धवः माध्वीर्न सन्तोषधीः मधुनक्तं सोमत्पार्थिवकुम्भजः मधुश्रवरस्सुनपिता मधुमानो वनस्पतिं मधुमानमस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधुना स्नापयामि फलोदकेन या फलमीर्या फलापुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूदास्तानो मुञ्चन्तकुम्मासः फलोदकस्नानं समर्पयामि फलोदकेन जलैवलोदकेन फलं मनोरफलं पुत्रपौत्रप्रवर्धनं स्नानस्य प्रदानेन अतस्यान्तिं प्रयश्च मे श्रीवीरभद्रेश्वरस्वामिने नमः कदलीफलोदकस्नानं समर्पयामि फलपञ्चामृतस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि पंचामृतस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि आवोष्टामयोपस्थानः महेरणाय यक्षसे योगस्वतमोरसः यक्षवादे देनः वसुदेव मकरः तस्मारङ्गमावो शिक्षेयाय हिन्वता आपो जनयदाजनः शुद्धोदकस्नानं समर्पयामि नमस्ते अस्तु रुद्ररूपेभ्यः आचार्यकृतावतं समर्पयामि नीराजनानं